ब्रह्माण सर्वकर्णासुच्यते सर्वकर्माणि पादं सर्वतोक्षिशिरोमुखं सर्वत्र श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृक्षैव निर्गुणं गुणभोक्तृ च शरीरस्य भूतानाम् अचरं चरमेव च सूक्ष्मत्वात्तनविज्ञेयं दूरस्थं चान्तिके च अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं प्रहिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योति नमसः सर्वस्य विश्रितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मन्वत्कारेण विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारं च गुणं चैव विद्धि प्रकृतिसम्भवान्